ॐ नमो नारसिंहाय नमः। मार्कण्डेय उवाच। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षमनन्तम् अजमव्ययम् केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियम् दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनम् माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं।